श्रीमहालक्ष्मीस्तोत्रम्। महेन्द्र उवाच। नमः कमलवासिन्ये नारायणे नमो नमः। कृष्णप्रियाय साराय पद्माय च नमो नमः। पद्मपत्रेषणाय च पद्मश्याय नमो नमः। पद्मसनाय पद्मिन्ये वैष्णव्ये च नमो नमः। सर्वसम्पत्स्वरूपाय सर्वदात्रे नमो नमः। सुखदाय मोक्षदाय सिद्धिदाय नमो नमः। हरिभक्ति प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थिताय च कृष्णेशाय नमो नमः। कृष्णशोभास्वरूपाय रत्नाढ्याय नमो नमः। सम्पत्यधिष्ठात्र दैव्ये महादेव्यै नमो नमः। सस्याधिष्ठात्र देव्ये च सस्यलक्ष्म्यै नमो नमः। नमो बुद्धिस्वरूपाय बुद्धिदाय नमो नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये। ग्रहलक्ष्मीश्च गृहीणां गेहे च ग्रहदेवता। सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी। अदिति देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वदा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धस्तवस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसाकरम्। जीवन्मृतं च विश्वं च सवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना च सम्भाष्यो बान्धवैर्बान्धवः सदा। तव्या हीनो बन्धुहीनस्तव्या युक्तः स्वबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। स्तनधयानां त्वं माता शिशूनां शैशवे यथा। तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः। त्वयक्तस्तनो मातृहीनः शौचे जीवति दैवतः। तव्या हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यातव्याहीना बन्धुहीनाश्च भिक्षुकः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्तिं देहि धनं देहि पुत्रां मह्यं च देहि मे। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितम्। सर्वाधिकारमेवं च प्रभावां च प्रतापकम्। जयं पराकरं युद्धे परम् ऐश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रस्य सर्वः सुरगणः सह। ननामस्रासुरनेत्रोऽयं मूर्ध्वा चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददो लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश्च सन्तुष्टा स्वं स्वं स्थानं च नारद। देवी ययो हरे क्रोडं हृष्टा शिरो दयासिनः। ययतुस्तो स्वसग्रहं ब्रह्मेशानो च नारदं। दत्त्वा शुभाशिषं तो च देवभश्च प्रीतिरूपकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेद्रा जराजरेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः। 5 लक्ष जपेनैव स्तोत्रसिद्धिर्भवे नृणां। सिद्धस्तोत्रं यदि पठेन् मासमेकं च सम्यतः। महासुखी च राजेन्द्रो भविष्यति न संशयः।
नमः कमलवासिन्ये नारायणे नमो नमः। कृष्णप्रियाय साराय पद्माय च नमो नमः। पद्मपत्रेषणाय च पद्मश्याय नमो नमः। पद्मसनाय पद्मिन्ये वैष्णव्ये च नमो नमः। सर्वसम्पत्स्वरूपाय सर्वदात्रे नमो नमः। सुखदाय मोक्षदाय सिद्धिदाय नमो नमः। हरिभक्ति प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्ष्यः स्थिताय च कृष्णेशाय नमो नमः। कृष्णशोभास्वरूपाय रत्नाढ्याय नमो नमः। सम्पत्यधिष्ठात्र दैव्ये महादेव्यै नमो नमः। सस्याधिष्ठात्र देव्ये च सस्यलक्ष्म्यै नमो नमः। नमो बुद्धिस्वरूपाय बुद्धिदाय नमो नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये। ग्रहलक्ष्मीश्च गृहीणां गेहे च ग्रहदेवता। सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी। अदिति देव माता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वदा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धस्तव स्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसाकरम्। जीवन्मृतं च विश्वं च सवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना च सम्भाष्यो बान्धवैर्बान्धवः सदा। तव्या हीनो बन्धुहीनस्तव्या युक्तः स्वबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। स्तनधयानां त्वं माता शिशूनां शैशवे यथा। तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः। त्वयक्तस्तनो मातृहीनः शौचे जीवति दैवतः। तव्या हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्न स्वरूपा त्वं मे प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यातव्याहीना बन्धुहीनाश्च भिक्षुकः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्तिं देहि धनं देहि पुत्रां मह्यं च देहि मे। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितम्। सर्वाधिकारमेवं च प्रभावां च प्रतापकम्। जयं पराकरं युद्धे परम् ऐश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रस्य सर्वः सुरगणः सह। ननामस्रासुरनेत्रोऽयं मूर्ध्वा चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददो लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश्च सन्तुष्टा स्वं स्वं स्थानं च नारद। देवी ययो हरे क्रोडं हृष्टा शिरोदयासिनः। ययतुस्तो स्वसग्रहं ब्रह्मेशानो च नारदं। दत्त्वा शुभाशिषं तो च देवभश्च प्रीतिरूपकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेद्रा जराजरेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः। 5 लक्ष्य जपेनैव स्तोत्रसिद्धिर्भवे नृणां। सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। नमः कमलवासिन्ये
नारायणे नमो नमः। कृष्णप्रियाय साराय पद्माय च नमो नमः। पद्मपत्रेषणाय च पद्मश्याय नमो नमः। पद्मसनाय पद्मिन्ये वैष्णव्ये च नमो नमः। सर्वसम्पत्स्वरूपाय सर्वदात्रे नमो नमः। सुखदाय मोक्षदाय सिद्धिदाय नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्ष्यः स्थिताय च कृष्णेशाय नमो नमः। कृष्णशोभास्वरूपाय रत्नाढ्याय नमो नमः। सम्पत्यधिष्ठात्रदेव्ये महादेव्यै नमो नमः। सस्याधिष्ठात्रदेव्ये च सस्यलक्ष्म्यै नमो नमः। नमो बुद्धिस्वरूपाय बुद्धिदाय नमो नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये। ग्रहलक्ष्मीश्च गृहीणां गेहे च ग्रहदेवता। सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी। अदिति देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वदा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धस्तवस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसाकरं। जीवन्मृतं च विश्वं च सवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना च सम्भाष्यो बान्धवैर्बान्धवः सदा। तव्या हीनो बन्धुहीनस्तव्या युक्तः स्वबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। स्तन्धयानां त्वं माता शिशूनां शैशवे यथा। तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः। त्वयक्तस्तनो मातृहीनः शौचे जीवति दैवतः। तव्या हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यातव्याहीना बन्धुहीनाश्च भिक्षुकः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्तिं देहि धनं देहि पुत्रां मह्यं च देहि मे। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितम्। सर्वाधिकारमेवं च प्रभावां च प्रतापकम्। जयं पराकरं युद्धे परम् ऐश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रस्य सर्वः सुरगणः सह। न नाम स्रासुरनेत्रोऽयं मूर्ध्वा चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददो लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश्च सन्तुष्टा स्वं स्वं स्थानं च नारद। देवी ययो हरे क्रोडं हृष्टा शिरोदयासिनः। ययतुस्तो स्वसग्रहं ब्रह्मेशानो च नारदं। दत्त्वा शुभाशिषं तो च देवभश्च प्रीतिरूपकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेद्रा जराजरेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः। पञ्चलक्ष्य जपेनैव स्तोत्रसिद्धिर्भवे नृणाम्। सिद्धस्तोत्रं यदि पठेन् मासमेकं च सम्यतः। महासुखी च राजेन्द्रो भविष्यति न संशयः।
नमः कमलवासिन्ये नारायणे नमो नमः कृष्णप्रियाय साराय पद्माय च नमो नमः पद्मपत्रेषणाय च पद्मश्याय नमो नमः पद्मसनाय पद्मिन्ये वैष्णव्ये च नमो नमः सर्वसम्पत्स्वरूपाय सर्वदात्रे नमो नमः सुखदाय मोक्षदाय सिद्धिदाय नमो नमः हरिभक्ति प्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्ष्यः स्थिताय च कृष्णेशाय नमो नमः कृष्णशोभास्वरूपाय रत्नाढ्याय नमो नमः सम्पत्यधिष्ठात्र दैव्ये महादेव्यै नमो नमः सस्याधिष्ठात्र देव्ये च सस्यलक्ष्म्यै नमो नमः नमो बुद्धिस्वरूपाय बुद्धिदाय नमो नमः वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये ग्रहलक्ष्मीश्च गृहीणां गेहे च ग्रहदेवता सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी अदिति देव माता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वदा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धस्तव स्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वं भस्मीभूतमसाकरं जीवन्मृतं च विश्वं च सवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना च सम्भाष्यो बान्धवैर्बान्धवः सदा तव्या हीनो बन्धुहीनस्तव्या युक्तः स्वबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी स्तन्धयानां त्वं माता शिशूनां शैशवे यथा तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः त्वयक्तस्तनो मातृहीनः स चे जीवति दैवतः तव्या हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्न स्वरूपा त्वं मे प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यातव्याहीना बन्धुहीनाश्च भिक्षुकः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि पुत्रां मह्यं च देहि मे कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमिप्सितम् सर्वाधिकारमेवं च प्रभावां च प्रतापकं जयं पराकरं युद्धे परम् ऐश्वर्यमेव च इत्युक्त्वा तु महेन्द्रस्य सर्वः सुरगणः सह ननामस्रासुरनेत्रोऽयं मूर्ध्वा चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददो लक्ष्मीः सन्तुष्टा सुरसंसदि ययुर्देवाश्च सन्तुष्टा स्वं स्वं स्थानं च नारद देवी ययो हरे क्रोडं हृष्टा शिरोदयासिनः ययतुस्तो स्वसग्रहं ब्रह्मेशानो च नारदं दत्त्वा शुभाशिषं तो च देवभश्च प्रीतिरूपकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद्रा जराजरेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः 5 लक्ष्य जपेनैव स्तोत्रसिद्धिर्भवे नृणां सिद्धस्तोत्रं यदि पठेन् मासमेकं च सम्यतः महासुखी च राजेन्द्रो भविष्यति न संशयः। नमः कमलवासिन्ये नारायणे नमो नमः।
कृष्णप्रियाय साराय पद्माय च नमो नमः। पद्मपत्रेषणाय च पद्मश्याय नमो नमः। पद्मसनाय पद्मिन्ये वैष्णव्ये च नमो नमः। सर्वसम्पत्स्वरूपाय सर्वदात्रे नमो नमः। सुखदाय मोक्षदाय सिद्धिदाय नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्ष्यः स्थिताय च कृष्णेशाय नमो नमः। कृष्णशोभास्वरूपाय रत्नाढ्याय नमो नमः। सम्पत्यधिष्ठात्रदेव्ये महादेव्यै नमो नमः। सस्याधिष्ठात्रदेव्ये च सस्यलक्ष्म्यै नमो नमः। नमो बुद्धिस्वरूपाय बुद्धिदाय नमो नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये। ग्रहलक्ष्मीश्च गृहीणां गेहे च ग्रहदेवता। सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी। अदिति देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वदा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धस्तवस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसाकरं। जीवन्मृतं च विश्वं च सवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना च सम्भाष्यो बान्धवैर्बान्धवः सदा। तव्या हीनो बन्धुहीनस्तव्या युक्तः स्वबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। स्तन्धयानां त्वं माता शिशूनां शैशवे यथा। तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः। त्वयक्तस्तनो मातृहीनः शौचे जीवति दैवतः। तव्या हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यातव्याहीना बन्धुहीनाश्च भिक्षुकः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्तिं देहि धनं देहि पुत्रां मह्यं च देहि मे। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमिप्सितं। सर्वाधिकारमेवं च प्रभावां च प्रतापकं। जयं पराकरं युद्धे परम् ऐश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रस्य सर्वः सुरगणः सह। ननामस्रासुरनेत्रोऽयं मूर्ध्वा चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददो लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश्च सन्तुष्टा स्वं स्वं स्थानं च नारद। देवी ययो हरे क्रोडं हृष्टा शिरो दयासिनः। ययतुस्तो स्वसग्रहं ब्रह्मेशानो च नारदं। दत्त्वा शुभाशिषं च देवभश्च प्रीतिरूपकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेद्रा जराजरेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः। 5 लक्ष्य जपेनैव स्तोत्रसिद्धिर्भवे नृणाम्। सिद्धस्तोत्रं यदि पठेन् मासमेकं च सम्यतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। नमः कमलवासिन्ये
नारायणे नमो नमः। कृष्णप्रियाय साराय पद्माय च नमो नमः। पद्मपत्रेषणाय च पद्मश्याय नमो नमः। पद्मसनाय पद्मिन्ये वैष्णव्ये च नमो नमः। सर्वसम्पत्स्वरूपाय सर्वदात्रे नमो नमः। सुखदाय मोक्षदाय सिद्धिदाय नमो नमः। हरिभक्ति प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्ष्यः स्थिताय च कृष्णेशाय नमो नमः। कृष्णशोभास्वरूपाय रत्नाढ्याय नमो नमः। सम्पत्यधिष्ठात्र दैव्ये महादेव्यै नमो नमः। सस्याधिष्ठात्र देव्ये च सस्यलक्ष्म्यै नमो नमः। नमो बुद्धिस्वरूपाय बुद्धिदाय नमो नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये। ग्रहलक्ष्मीश्च गृहीणां गेहे च ग्रहदेवता। सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी। अदिति देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वदा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धस्तवस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसाकरम्। जीवन्मृतं च विश्वं च सवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना च सम्भाष्यो बान्धवैर्बान्धवः सदा। तव्या हीनो बन्धुहीनस्तव्या युक्तः स्वबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। स्तनधयानां त्वं माता शिशूनां शैशवे यथा। तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः। त्वयक्तस्तनो मातृहीनः स चे जीवति दैवतः। तव्या हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यातव्याहीना बन्धुहीनाश्च भिक्षुकः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्तिं देहि धनं देहि पुत्रां मह्यं च देहि मे। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमिप्सितम्। सर्वाधिकारमेवं च प्रभावां च प्रतापकम्। जयं पराकरं युद्धे परम् ऐश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रस्य सर्वः सुरगणः सह। ननाम स्रासुरनेत्रोऽयं मूर्ध्वा चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददो लक्ष्मीः सन्तुष्टासुरसंसदि। ययुर्देवाश्च सन्तुष्टा स्वं स्वं स्थानं च नारद। देवी ययो हरे क्रोडं हृष्टा शिरोदयासिनः। ययतुस्तो स्वसग्रहं ब्रह्मेशानो च नारदं। दत्त्वा शुभाशिषं तो च देवभश्च प्रीतिरूपकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेद्रा जराजरेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः। 5 लक्ष्य जपेनैव स्तोत्रसिद्धिर्भवे नृणाम्। सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। नमः कमलवासिन्ये
नारायणे नमो नमः। कृष्णप्रियाय साराय पद्माय च नमो नमः। पद्मपत्रेषणाय च पद्मश्याय नमो नमः। पद्मसनाय पद्मिन्ये वैष्णव्ये च नमो नमः। सर्वसम्पत्स्वरूपाय सर्वदात्रे नमो नमः। सुखदाय मोक्षदाय सिद्धिदाय नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्ष्यः स्थिताय च कृष्णेशाय नमो नमः। कृष्णशोभास्वरूपाय रत्नाढ्याय नमो नमः। सम्पत्यधिष्ठात्रदेव्ये महादेव्यै नमो नमः। सस्याधिष्ठात्रदेव्ये च सस्यलक्ष्म्यै नमो नमः। नमो बुद्धिस्वरूपाय बुद्धिदाय नमो नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये। ग्रहलक्ष्मीश्च गृहीणां गेहे च ग्रहदेवता। सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी। अदिति देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वदा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धस्तवस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसाकरं। जीवन्मृतं च विश्वं च सवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना च सम्भाष्यो बान्धवैर्बान्धवः सदा। तव्या हीनो बन्धुहीनस्तव्या युक्तः स्वबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। स्तन्धयानां त्वं माता शिशूनां शैशवे यथा। तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः। त्वयक्तस्तनो मातृहीनः शौचे जीवति दैवतः। तव्या हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यातव्याहीना बन्धुहीनाश्च भिक्षुकः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्तिं देहि धनं देहि पुत्रां मह्यं च देहि मे। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं। सर्वाधिकारमेवं च प्रभावां च प्रतापकं। जयं पराकरं युद्धे परम् ऐश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रस्य सर्वः सुरगणः सह। ननामस्रासुरनेत्रोऽयं मूर्ध्वा चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददो लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश्च सन्तुष्टा स्वं स्वं स्थानं च नारद। देवी ययो हरे क्रोडं हृष्टा शिरोदयासिनः। ययतुस्तो स्वसग्रहं ब्रह्मेशानो च नारदं। दत्त्वा शुभाशिषं तो च देवभश्च प्रीतिरूपकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेद्रा जराजरेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः। 5 लक्ष्य जपेनैव स्तोत्रसिद्धिर्भवे नृणाम्। सिद्धस्तोत्रं यदि पठेन् मासमेकं च सम्यतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। इति श्रीमहालक्ष्मीस्तोत्रं सम्पूर्णम्।